ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरुच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य समासप्रकरणे तत्पुरुषसमासप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे आदौ तावत् तत्पुरुषः इति अधिकारसूत्रं पठितम्। अधिकारोऽयं प्राग्बहुव्रीहेः अर्थात् शेषो बहुव्रीहिः इत्यतः पूर्वम् अयमधिकारो भवति इति तत्र उक्तम्। ततः द्विगुश्च इति सूत्रं पठितम्। द्विगुरपि तत्पुरुषसंज्ञः स्यात् इति तस्य अर्थः दृष्टः। किञ्च ग्रन्थकारेण स्वकीयं मतमपि अत्र किञ्चन उपस्थापितं यत् इदं सूत्रं त्यज्यते चेदपि क्लेशो नास्ति। संख्यापूर्वो द्विगुश्च इति पठित्वा चकारबलेन संज्ञाद्वयसमावेशस्य अत्र शक्यत्वात् सुवचत्वाद्वा तत्र द्विगुश्च इत्यस्य सूत्रस्य अपेक्षा नास्ति। ततः अपि च द्विगुः नाम कः सः तु अग्रे वक्ष्यते इत्यपि सूचितं। नाम अस्माभिः चर्चया ज्ञातं द्विगोः तत्पुरुषसंज्ञायां तु प्रयोजनमुक्तं समासान्तः प्रयोजनं भवति पञ्चराजम् इत्यादि सिद्ध्येत्। अतः अस्य तत्पुरुषसंज्ञा अपि विधेया इत्युच्यते। ततः द्वितीयाश्रितातीतपतितगताद्यस्तप्राप्तापन्नैः इति सूत्रं पठितम्। अस्य सूत्रस्य अर्थः दृष्टः। द्वितीयान्तं श्रितादिप्रकृतिकैः सुबन्धैः सह वा समस्यते सः तत्पुरुषः इति। कृष्णश्रितः दुःखमतीतो दुःखातीतः इत्यादीनि तत्र उदाहरणानि अस्माभिः दृष्टानि अवशिष्टानि च। व्याख्यायामपि दृष्टानि। व्याख्यायां च पतित इति शब्दे इट् कथं सिद्ध्यति इति तत्र एतत् सूत्रे निपातनवशादेव अत्र इट् सिद्ध्यति, अन्यथा तत्र यस्य विभाषा इत्यनेन इण्निषेधः सम्प्राप्तो भवति इत्युक्तम्। ततः गम्यादीनाम् उपसङ्ख्यानम् इति वार्तिकम् अस्माभिः पठितम्। तत्र गम्यादिप्रकृतिकैः सुबन्तैः अपि द्वितीयान्तं समस्यते, तस्य अर्थः दृष्टः। तत्पुरुषः च सः भवति। ग्रामं गमि ग्रामगमि अन्नं बुभुक्षुः अन्नबुभुक्षुः इति रूपद्वयं साधितम्। गमि बुभुक्षु इत्यादयः शब्दाः गम्यादिषु अन्तर्भवन्ति इति च अस्माभिः तत्र सामान्येन विचारितम्। ततः स्वयङ्क्तेन इति सूत्रम् अस्माभिः पठितं। तत्र द्वितीया इति न सम्बध्यते अयोग्यत्वात्, यतोहि तत्र कर्तृशक्तिप्रधानत्वमेव अस्य अव्ययस्य भवति। अतः कृत्वा द्वितीया इत्यस्य सम्बन्धः नास्ति। तत्र स्वयङ्कृतस्यावत्यं स्वायङ्कृतिः इति उदाहरणं सप्रयोजनं तत्र चर्चितं। व्याख्यायां तु स्वयङ्कृतः इत्यत्र समासस्वरः प्रयोजनं भवति इति उक्तम्। ततः खट्वाक्षेपे इति सूत्रं पठितं। खट्वा प्रकृतिकं द्वितीयान्तं तान्तप्रकृतिकेन सुबन्धेन समस्यते निन्दायाम् इति तस्य अर्थः दृष्टः। खट्वा रूढो जाल्मः इति उदाहरणं दृष्टम्। अयं नित्यसमासः भवति, यतोहि वाक्यद्वारा तु निन्दा न गम्यते, निन्दा न अवगम्यते। अतः नित्यसमासः नाम विभाषाधिकारे सत्यपि अयं नित्यसमासः भवति। यत्र तु वाक्यं तत्र तु तत्त्वकथनं न तु निन्दा। ततः सामीति सूत्रं पठितं। तत्र सामीति अव्ययं क्तान्तप्रकृतिसुबन्धेन समस्यते इति तस्य अर्थः दृष्टः।
ततः तत्र कालाः इति सूत्रं पठितुम् आरब्धं वर्तते। सूत्रे कति पदानि सन्ति, किञ्च तत्र किं किम् अत्र अनुवर्तते इति अस्माभिः किञ्चिदिव गते पाठे आरब्धम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयस्तावत् इत्थमासन्। तथा च भाष्यम् अधीत्य स्नात्वा गुर्वरनुज्ञातेन खट्वा आरोढव्य यस्तावदन्यथा करोति स खट्वारूढो यञ्जालमित्युच्यते इति। अत्र जालमित्यनेन उद्वृत्ते अयं शब्दो रूढः अवयवार्थे तु नाभिनिवेष्टव्यम् इति सूचितं। सामीत्यव्ययमर्थे वर्तते। तत्क्तान्तप्रकृतिकसुबन्तेन समस्यते इत्यर्थः। सामिकृतमिति समासाभावे तु तद्धितवृत्तौ सामिकार्तिरिति स्यादिति भावः। कालाः तेन इत्येव, तेन इत्यनुवर्तते एव इत्यर्थः। सम्यक् इति तत्र व्याख्यागतः च एतावान् भागः अस्माभिः स्पृष्टः। एवञ्च अयं प्रथमः पाठः तत्पुरुषप्रकरणस्य अस्माकं क्रमे प्रवृत्तः। अधुना तावत् द्वितीयः पाठः तत्पुरुषप्रकरणस्य अस्माकं क्रमे आरब्धो भवति। तत्र व्याख्यातारम् अनुसरामः। कथयति कालवाचिप्रकृतिकद्वितीयान्ताः, नाम कालवाचकाः शब्दाः अपेक्षिताः। एवं खलु, नाम कालवाचकशब्दः प्रकृतिभूतः अस्ति यस्य द्वितीयान्तस्य पदस्य, एवम् अवगन्तव्यम्। कालवाचिप्रकृतिकद्वितीयान्ताः तत्प्रत्ययान्तप्रकृतिकसुबन्तेन, नाम तादृशेन सुबन्तेन यस्य सुबन्तस्य प्रकृतिः क्तान्तः कश्चन शब्दः भवति इति। वा समस्यन्ते इत्यर्थविकल्पेन समस्यन्ते इत्युच्यते। इति तु सूत्रार्थः। अधुना अग्रे व्याख्याता कथम् अग्रिमं सिद्धान्तं प्रवेशयन्नस्ति अस्मान् इत्यत्र अवधानं कुर्मः। कथयति ननु अत्यन्तसंयोगे च इत्युत्तरसूत्रेणैव सिद्धेः किमर्थमिदमित्युताः। अग्रेव सूत्रमस्ति किम् अत्यन्तसंयोगे च, तेनैव खलु सिद्ध्यति। एतस्य सूत्रस्य उदाहरणं कुतः, आरम्भः कुतः इत्यतः किमाह अनत्यन्तेति मूले पश्यन्तु। अनत्यन्तसंयोगार्थं वचनम्। अत्यन्तसंयोगत्वस्य परिचयश्च अस्माकं कालाध्वनोऽत्यन्तसंयोगे इत्यत्र प्रवृत्तः। अतः अत्यन्तसंयोगो नाम कः, कश्च अनत्यन्तसंयोगः इत्येतस्मिन् विषये अस्माकं ज्ञानम् अस्ति। तर्हि अनत्यन्तसंयोगार्थम् इदं सूत्रम् आरब्धं वर्तते इति अत्र स्फुटतया ज्ञेयम्। सम्यक्। अधुना उदाहरणं प्रविशामः। मासप्रमितः प्रतिपच्चन्द्रः इत्युच्यते। तत्र मासं प्रमित इति विग्रहः व्याख्याता कथयति प्रपूर्वकात् माधातोः आदिकर्मणि क्तः कर्तरि च इति कर्तरि क्तः इत्यस्ति विशेषः। नाम मासं प्रमित इत्यत्र प्रमित इति शब्दः साधितः खलु। मासशब्दः तु कालवाचकः, क्तान्तशब्दः कः, प्रमितः। अत्र कथयति अस्य व्युत्पत्तिं कथयति प्रपूर्वकात् माधातोः आदिकर्मणि क्तः कर्तरि च इति अग्रे पठिष्यते इति कर्तरिक्तप्रत्ययः अयं वर्तते इत्युच्यते इत्युक्तं। सम्यक्। तर्हि प्रकृते कालवाचकः मास् इति शब्दः तस्य क्तान्तेन समासः भवति। अपि च अत्र अनत्यन्तसंयोगार्थः गम्यमानः अपि अस्ति। अतः इदमुच्यते।
कथ्यते मासं परिच्छेत्तुमिति मूले पश्यन्तु मासं परिच्छेत्तुम् आरब्धवान् इत्यर्थः कः चन्द्रः कीदृशः मासप्रमितः चन्द्रः पुनश्च कीदृशः प्रतिपच्चन्द्रः प्रतिपत्तिथेश्चन्द्रः इति भावः कथयति व्याख्याता इह प्रतिपच्चन्द्रेण मासस्य नात्यन्तसंयोग इति भावः अतः अनत्यन्तसंयोगे अपि समासोऽयं कालवाचकस्य शब्दस्य क्तान्तेन सह भवेत् तदर्थं पृथक् सूत्रं कालाः इति कृतमिति भावः सम्यक् तदा आम् अस्तु आम् एतद् सूत्रगतः विशेषः सम्पन्नः अत्र अधुना वयम् अग्रिमं सूत्रं पठामः सूत्रं वर्तते अत्यन्तसंयोगे च इत्यस्ति तत्र अत्यन्तश्चासौ संयोगश्च अत्यन्तसंयोगः कर्मधारयः भवति तस्मिन् अत्यन्तसंयोगे सम्यक् च इति अव्ययपदं भवति अग्रे कथयति कालाः इत्येव मूले कालाः इत्येव नाम कालाः इत्येतस्य अनुवर्तनं भवत्येव इति भावः अपि च सुपु सह सुपा समासः तत्पुरुषः विभाषा द्वितीया षदादित्यादिसूत्रात् द्वितीया इति च अनुवर्तते व्याख्याता कथयति तेन नाम कालाः इत्येव तेन अत्यन्तसंयोगे कालवाचिनः द्वितीयानन्दाः सुबन्धेन वा समस्यन्त इति लभ्यते इत्यर्थः नाम समस्यन्ते इति लभ्यते इत्यर्थः नाम अयं सूत्रार्थः अत्र सम्प्राप्तः भवति इति भावः समीचीनम् इदानीम् अग्रे कथयति ननु कालाः इति पूर्वसूत्रेणैव सिद्धे किमर्थमिदम् इत्यतः आह एवं खलु कालाः इति उच्यताम् अत्यन्तसंयोगेपि अनत्यन्तसंयोगेपि इति निर्बन्धो न स्थाप्यताम् उभयथापि रूपसिद्धिः भविष्यत्येव खलु कालाः इत्येव उच्यतां तत्र अत्यन्तसंयोगो वा अनत्यन्तसंयोगो वा इति प्रसङ्गः एव नास्ति तर्हि उभयत्रापि नाम अत्यन्तसंयोगे गम्यमाने अपि अनत्यन्तसंयोगे गम्यमाने अपि तत्र समासः सेत्स्यति एव खलु कुतः इदं सूत्रारम्भः इति चेत् उच्यते अक्तान्तार्थमिदम् अतएव व्याख्यातः सूत्रार्थकथनसमये द्वितीयान्तः सुबन्तेन वा समस्यन्ते इत्युक्तं क्तान्तेन सुबन्तेन वा समस्यन्ते इति नोक्तम् एवं खलु अक्तान्तार्थमिति कथयति अत्र तेन इति निवृत्तमिति भावः स्वयं तेन इत्यतः तेन इति अत्र न समस्यते इति भावः मुहूर्तं सुखं मुहूर्तसुखम् इति उदाह्रियते अत्यन्तसंयोगे द्वितीयाकेन कालाद्धनोरत्यन्तसंयोगे इत्यनेन मुहूर्तव्यापिसुखम् इत्यर्थः नाम उदाहरणस्य अर्थः उच्यते नाम मुहूर्तं यावत् घटिद्वयं यावत् अनवरतं सुखम् इति भावः सम्यक् इति एतावान् विशेषः एतत् सूत्रगतः भवति एवञ्च द्वितीया तत्पुरुषसमासप्रपञ्चनमपि इह सम्पन्नताङ्गतं भवति समीचीनम् इदानीम् अग्रिमं सूत्रमत्र पठामः सूत्रं वर्तते व्याख्याता इङ्गितं करोति तृतीया तत्कृत मूले द्रष्टव्यं तृतीया तत्कृतार्थेन गुणवचनेन इति कथयति समीचीनं तत्र तृतीया इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति द्वितीयं पदं किम् अस्ति सूत्रे तद् व्याख्याता कथयति पश्यन्तु तत्कृत इत्यस्य अव्यवहितम् अपि अर्थेन इति प्रत्यज्य नैव सः किञ्चित् अन्यत् कथयति अस्तु मूले कथयन् अस्ति मूले पश्यन्तु तत्कृत इति लुप्ततृतीयाकं तत्कृत इति पृथक्तया पदं वर्तते तत्कृतेन इति परन्तु तृतीया तत्र लुप्ता वर्तते इति व्याख्यानात् तथा निर्णयः क्रियते
अस्तु, व्याख्याता किं कथयति इति आदौ पश्यामः। तत्कृत इत्यस्य अव्यवहितम् अपि अर्थेन इति परित्यज्य, तत्कृत अर्थेन मूले अस्ति खलु, अर्थेन अत्र व्यवधानं न दृश्यते मध्ये। अव्यवहितत्व नाम संहितैव दृश्यते। परित्यज्य गुणवचनेन इत्यत्र अन्वयं वक्तुमाह, नाम गुणवचनेन इत्यत्र अन्वयः वर्तते कस्य, तत्कृत इति एतावतः भागस्य। अतः तदर्थं विशेषतया कथयति। किं कथयति? तत्कृत इति लुप्ततृतीयाकम् इति। तत्कृतेन इति अस्ति वस्तुतः तत्, परन्तु तत्र विभक्तेः लुकं कृतवान् अस्ति सूत्रकारः। तत्कृत इति पृथगेव पदम् इति भावः। कथयति? तत्र तृतीया इत्यनेन तृतीयान्तं विवक्षितम्। कुतः? प्रत्ययग्रहणे दन्ताः ग्राह्याः इति पठ्यते खलु अस्माभिः। अतः अग्रे कथयति, तत्कृतेति लुप्ततृतीयाकं भिन्नं पदम्। तत् मूलेपि उक्तमेव। तच्छब्देन तृतीयान्तपरामर्शिना तदर्थो लक्ष्यते। एवं खलु, तृतीयान्तपरामर्शिना तदर्थः लभ्यते। केन? तच्छब्देन। तद् उदाहरणे स्पष्टीभविष्यति। यदि तत्कृत इत्येतच्च गुणद्वारा गुणवचने अन्वेति। सम्यक्। गुणवचनेन इत्युक्तं खलु, तत्र अन्वेति इति भावः। गुणवचनशब्दे अन्वेति इति भावः। ततश्च सूत्रार्थं कथेन अस्ति व्याख्यातः। ततश्च तृतीयान्तकृतः यः गुणः तद्वाचिनः समस्यते। अर्थशब्देन च तृतीयान्तं समस्यते इति वाक्यद्वयं सम्पद्यते भाष्ये स्थितं। नाम भाष्यं पुरस्कृत्य एतादृशं व्याख्यानमत्र क्रियते इति भावः। तदाह तृतीयान्तमित्यादिना सूत्रार्थः द्रष्टव्यः। तृतीयान्तं तृतीयान्तार्थकृतगुणवचनेन अर्थशब्देन च सह समस्यते। पूर्णतया नाम वाक्यद्वयमत्र सम्पन्नं। तत्रापि प्रथमं वाक्यं यदस्ति तस्य इतोपि स्पष्टतया अवगमनम् उदाहरणत्वेन भविष्यति। नाम गुणवचनत्वं किम्, अपि च तृतीयान्तार्थकृतगुणवचनत्वं किं, कस्य, कथं च भवति, उदाहरणे तत्सर्वं स्फुटीभविष्यति। कथयति? गुण इत्येतस्य तत्कृतत्वसापेक्षत्वेऽपि सौत्रः समासः। एवं खलु, नाम गुण इत्येतस्य अन्वयः तत्कृत इत्यनेन सह वर्तते। नाम तर्हि गुणवचनेन इति कथं समासः क्रियते इति चेत् असामर्थ्येपि अयं सौत्रस्समासः असमर्थसमासः इति वक्तुं शक्यः इति भावः। कथयति? इदं सूत्रं कृतशब्दार्थद्वारक एव सामर्थ्ये वर्तते। कृतशब्दार्थद्वारकः एव, अथवा इदं सूत्रं कृतशब्दार्थद्वारकम् एव इति वा वक्तव्यं वा इति भावयामि। सामर्थ्ये वर्तते, अस्तु, न तु साक्षात् परस्परान्वये इति भाष्ये स्पष्टं। नाम अन्वये यत्र किञ्चित् इतस्ततः पदेषु अन्वयः नाम सम्बन्धः ज्ञातव्यः भवति, साक्षात् सम्बन्धः अत्र न द्रष्टव्यः। न च घृतेन पाटवम् इत्यत्र अतिप्रसङ्गशङ्क्यः। गुणेन इति सिद्धे वचनग्रहणात् गुणोपसर्जनद्रव्यवाचिशब्दः गृह्यते इति व्याख्यानात्। नाम कीदृशः, नाम गुणशब्देन अत्र किं ग्राह्यम् इति अपि अत्र विमर्शः कृतः वर्तते। अस्तु, अधुना उदाहरणं पश्यामः। उदाहरणमस्ति शङ्कुलाखण्डः इति। तत्र शङ्कुलयाखण्डः इत्यत्र नाम शङ्कुलयाखण्डः इति तृतीयाविभक्तेः शङ्कुलयाखण्डः इति विग्रहवाक्यं भवति। शङ्कुलय इति तृतीयान्तं वर्तते, खण्डः इति प्रथमान्तं वर्तते। शङ्कुला इत्येतस्मात् तृतीयाविभक्तेः एकवचने टा इति प्रत्ययः भवति। अतः शङ्कुला टा खण्डसु इति अलौकिकविग्रहः भवति। तृतीया तत्कृतार्थेन गुणवचनेन समासः प्रातिसंज्ञा सुबुरुक् इत्यादिकं सर्वं भवति। व्याख्याता कथयति, देवदत्त इति शेषः शङ्कुलाखण्डः देवदत्तः
कुतः पश्यन्तु, शङ्कुलाखण्डो देवदत्तः इत्येव भाष्ये उदाहृतं। नाम भाष्ये इत्थम् अत्र उदाहरणं दृश्यते इति भावः। कोऽर्थः शङ्कुलया खण्डः नाम, शङ्कुला नाम शस्त्रविशेषः, तेन कृतः खण्डविशेषः शङ्कुलाखण्डः, एवं खलु। अतः प्रकृते तृतीयान्तं तु वर्तते शङ्कुलया। तृतीयान्तार्थकृतगुणवचनेन, एवं खलु। नाम तत्र तृतीयान्तस्य शब्दस्य यः अर्थः सम्यक् तद्वारा यः खण्डादिः कृतः वर्तते, तादृशगुणवाचकेन शब्देन सह अपि च अर्थशब्देन सह अपि समासः भवति इति तत्र अस्माभिः अवगन्तव्यं भवति। सम्यक्। तर्हि परन्तु व्याख्यात्र यदिदम् उच्यमानमस्ति खलु, शङ्कुलाखण्डः देवदत्तः, अत्र तु इत्थं भासते यत् देवदत्तः इति शब्दस्य विशेषणम् अथवा अस्य पदस्य विशेषणं शङ्कुलाखण्डः इति स्याद् वा इति। भाष्यस्थम् उदाहरणं यदि पश्यामः, देवदत्तः शङ्कुलाखण्डः अस्ति, कथं सङ्गतिः? देवदत्तशब्दस्य शङ्कुलाखण्डः इति विशेषणं शक्यं वा? शङ्कुलया खण्डः शङ्कुलाखण्डः इति तु अस्तु, एतादृशं विषयं किम् अस्माकं तत्त्वोधनिकारः कथयति वा? शङ्कुलया खण्डः करणे अत्र तृतीया, अस्तु, शङ्कुला करणरूपा वर्तते, एवं खलु। ओ खण्डः, तर्हि तत्र खण्डविशेषः क्रियते खलु, नाम कस्यचित् भागस्य खण्डः क्रियते। तत्र खण्डः तु देवदत्तस्यापि शक्यः खलु, एवं खलु। परन्तु काष्ठविशेषः वा अत्र गृहीतुं शक्यं खलु। देवदत्तस्य मध्यभागात् छेदनं कृत्वा अथवा भागद्वयं कृत्वा तस्य एकः खण्डः गृहीतः, अथवा यः खण्डः तस्य वर्तते, तस्य कृते शङ्कुलाखण्डः इति उच्यमानमस्ति वा इति सकृद्भाष्यमपि अत्रत्यं द्रष्टव्यम्। अस्तु, व्याख्याता अग्रे किं कथयति पश्यामः। खडिभेदने भावे घञ्, खण्डः इत्यत्र कः धातुः इति कथयति। भावे घञ् प्रत्ययः अस्ति, खण्डनं खण्डः, एवं खलु। मत्वर्थीयः हर्षाद्यच, अस्तु अस्तु अस्तु, अधुना अवगम्यते। खण्डनं खण्डः, सम्यक्। भावे घञ् अस्ति, पुंसि अपि श्रूयते। मत्वर्थीयः हर्षाद्यच, खण्डः अस्य अस्ति इति, सोऽपि खण्डः एव। शङ्कुलया इति करणे तृतीया, सम्यक्। शङ्कुलाकृतखण्डनक्रियावान् इत्यर्थः। ओहो, तत्र शङ्कुलाखण्डः देवदत्तः इत्यस्य कोऽर्थः? शङ्कुलाकृतखण्डनक्रियावान् कः? देवदत्तः। अतः देवदत्तः शङ्कुलाखण्डः देवदत्तः वर्तते इति। तर्हि वस्तुतः शङ्कुलाखण्डः इत्यत्र शङ्कुलया खण्डः शङ्कुलाखण्डः इति सामान्येन आदौ समासः कर्तव्यः, सम्यक्। परन्तु अयं खण्डशब्दः यः वर्तते तत्र मत्वर्थीयः अर्षाद्यचपि शक्यः कर्तुं। खण्डः अस्य अस्ति इति खण्डः, खण्डनं खण्डः, सः अस्य अस्ति इति खण्डः, मत्वर्थे अत्र अच् प्रत्ययः वर्तते। ततः शङ्कुलया खण्डः, अयं शङ्कुलया खण्डः सम्पन्नः वर्तते, नाम यस्य खण्डं वर्तते, खण्डम् अस्य अस्ति इति अर्थे यस्य खण्डः खण्डनं वा खण्डः वा वर्तते सः शङ्कुलया खण्डः जातः वर्तते इत्यर्थः, एवं किल। अतः एतादृशं विशिष्टमर्थमादाय एव भाष्यस्य उदाहरणस्य अर्थः अवगन्तव्यः। वस्तुतः शङ्कुलया खण्डः इति मत्वर्थं विहायापि उदाहरणं तु शक्यते, क्लेशः नास्ति, नाम शस्त्रविशेषेण कृतः खण्डः इति भावः, सम्यक्।
अस्तु, अग्रे अत्र इतोपि केचन विचाराः सन्ति, तान् विचारान् अपि पठामः। यत्तु परन्तु अत्र उदाहरणे इतोपि स्पष्टता कर्तव्या, सूत्रार्थस्य सङ्गतिः कर्तव्या। किमुक्तं पश्यन्तु, तृतीयान्तं तृतीयान्तार्थकृतगुणवचनेन समस्यते इति एकं वाक्यं, तस्यैव उदाहरणं वयं पश्यन्तः स्मः। अर्थशब्देन सह उदाहरणं तु अग्रे धान्येन अर्थः धान्यार्थः इति वक्ष्यते। तर्हि तृतीयान्तं किं शङ्कुलया, तृतीयान्तार्थकृतगुणवचनेन, एवं खलु। तर्हि तदेव प्रकृते तृतीयान्तः यः शब्दः तस्य यः अर्थः शङ्कुला नाम शस्त्रविशेषः, तेन तृतीयान्तार्थकृतेन गुणवचनेन, तेन गुणवचनत्वम् अत्र कस्य वर्तते, तत्कृतेन नाम शङ्कुलयैव सः गुणवचनभूतः अस्माकं सविधे लब्धः भवेत्। सः कः, खण्डविशेषः, नाम खण्डः शङ्कुलैव कृतः भवेत्। शङ्कुला तत्र करणरूपा भवेत्, शङ्कुलामाध्यमेनैव तस्य खण्डस्य सम्प्राप्तिः जाता स्यात्, नान्यथा। तत् प्रत्युदाहरणे इतोपि स्पष्टं भविष्यति। अतः पूर्णतया विषयः यदि न स्पष्टः तर्हि किञ्चित् प्रतीक्षतां, प्रत्युदाहरणे विषयः स्फुटतां यास्यति। अग्रे कथयति, यत्तु आकडारादेका संज्ञा इति सूत्रभाष्ये, एवं खलु, आम्, समासकृदन्ततद्धितान्ताव्ययसर्वनाम जातिसङ्ख्यासंज्ञा शब्दभिन्नम् अर्थवच्छब्दस्वरूपं गुणवचनसंज्ञं भवति इत्युक्तम्, एवं खलु। अयं विचारः अस्माभिः वोतो गुणवचनादित्यत्रापि पूर्वं स्त्रीप्रत्ययप्रकरणे पठितमासीत्, भवन्तः स्मरेयुः। तदेतत् प्रकृतेन प्रवर्तते, नाम तादृशं लक्षणम् अत्र न प्रवर्तते, नाम गुणलक्षणं यत् तत्र उक्तं तद् अत्र न ग्राह्यं। गुणमुक्तवता गुणवचनेन इति भाष्येण यौगिकत्व अवगमात्, तत्र भाष्यस्यैव काचित् युक्तिः अस्ति, अतः तत्र सः तादृशं लक्षणमत्र गुणशब्दविषये नावगन्तव्यम्। अतोऽत्र गुणशब्देन धर्ममात्रं विवक्षितम्। शङ्कुलया किं क्रियते, खण्डः क्रियते। शङ्कुलायाः कश्चन धर्मविशेषः वर्तते, कस्यचित् नाम सः शस्त्रविशेषः एव तादृशः भवति, कस्यचित् द्वैधीकरणं कर्तव्यं। एवञ्च खण्डशब्दस्य क्रियावचनत्वेपि न क्षतिः। तत्त्वबोधिन्यान्तो, अत्रैव अस्ति तत्त्वबोधिनी अपि, अतः यदि भवतां पुरतः अस्ति, परन्तु व्याख्याता कथयति वोतो गुणवचनात् इत्यत्र सत्त्वे निविशिते अपैति इत्यादि लक्षितः गुणः अत्र गृह्यते इत्युक्तम् इति तत्त्वबोधिनीकारः कथयति। इदं च लक्षणं सत्त्वे निविशिते अपैति इदमपि अस्माभिः वोतो गुणवचनात् इत्यत्र श्रुतं। तद्व्याख्यावसरे क्रियायाः गुणत्वं नास्ति इत्यप्युक्तम्, एवं खलु। इह तु खण्डशब्दस्य क्रियावाचिनोऽपि गुणवचनत्वम् आस्थितं, तत्तु प्रकृतसूत्रभाष्यविरुद्धत्वात् पूर्वोत्तरविरुद्धत्वात् चोपेक्ष्यम्, तत्त्वबोधिनीकारमतम्। अर्थशब्देन एवमेव। तर्हि एतावता उदाहरणं सम्पन्नं, सम्यक्। एकमिदम् उदाहरणं प्रदत्तम्। इदानीम् अर्थशब्देन उदाहरणमग्रे उच्यते। कथयति, अर्थशब्देन समासमुदाहरति धान्येन इति मूले पश्यन्तु। धान्येन अर्थः धान्यार्थः। कथयति, अर्थशब्दः धनपरः, हेतौ तृतीया, हेतौ इत्यनेनैव सूत्रेण कारकप्रकरणे पठिता वर्तते। धान्यहेतुकं धनमित्यर्थः, सम्यक्। धान्यहेतुकं धनमित्यर्थः, धान्यार्थः इति भावः, खलु, नाम धान्येन प्रयोजनमिति भावः। अग्रे कथयति, अत्र धनस्य धान्यहेतुकत्वे अपि तत्करणत्वाभावात् अप्राप्तौ पृथगुक्तिः इति, नाम हेतौ तृतीया अस्ति, करणे तृतीया नास्ति, अतः प्रकृते अप्राप्तौ पृथगुक्तिः, समासः न प्राप्तः भवति स्म, अतः अर्थशब्दस्य पृथक्तया ग्रहणं सूत्रे कृतं वर्तते इति भावः। धान्येन इति प्रकृत्यादित्वात् तृतीया, एवं खलु, हेतौ तृतीया इति कथयति खलु, अधुना प्रकृतित्वात् तृतीया कथयति, धान्येन अर्थः धान्यार्थः।
प्रकृत्यादिभ्यो उपसङ्ख्यानम् इत्युच्यते खलु। परन्तु अधुनैव उपरि हेतौ तृतीया इत्युक्तवान् खलु। अधुना प्रकृत्यादित्वात् तृतीया इति कथयन् अस्ति। अतः स्ववचनविरोधः एव जायते वा व्याख्यातुः इति चिन्तयामः, पश्यामः। अस्तु, अग्रेपि किमपि विशेषं कथयन् अस्ति वा इति पश्यामः। कथयति धान्याभिन्नं धनम् इत्यर्थः इति केचित् केषाञ्चन मतम् इति वा। अस्तु, अग्रे कथयति ननु शङ्कुलया खण्डः इत्यत्र कर्तृकरणे कृता बहुलम् इत्येव सिद्धे। कर्तृकरणे कृता बहुलम् अग्रे पठिष्यते। तत्कृतेति व्यर्थमित्यतः व्यर्थमिति पृच्छति। किं तत्कृतेति, किं नाम तत्कृतेति कुतः उच्यते। कथयति गुणवचनेन चेत् तत्कृतेन एविति नियमार्थं तत्कृतग्रहणम् इति अभिप्रेत्य प्रत्युदाहरति अक्षणाकारण इति। एवं खलु। यथा शङ्कुलया खण्डः क्रियते, तथा अक्षणा कोऽपि काणः क्रियते वा। अक्षि अर्थात् नेत्रं यद् वर्तते, स्वकीयं नेत्रम् अस्मान् काणं कुर्याद् वा, न खलु। नेत्रं तु काणत्वं प्राप्नोति केनचन शस्त्रेण वा, दुर्घटनया वा, अथवा प्रकारान्तरेण। अस्माकं नेत्रं तु अस्मान् काणं न करोति। यथा शङ्कुला खण्डं करोति, तद्वत् नेत्रम् अथवा अक्षि काणं न करोति कमपि। एवं खलु। अतः अत्र तत्कृतत्वं न गम्यते इति कृत्वा समासोऽपि न भवति इति भावः। तदेव व्याख्याता कथयन् अस्ति। न ह्यक्षणाकारणत्वं कृतं, किन्तु रोगादिना इति भावः। किन्तु रोगादिना अथवा दुर्घटनया अथवा आघातविशेषेण वा कारणत्वं भवति इति भावः। सम्यक् मन्ये इतोपि सूत्रार्थस्पष्टता जाता स्यात्। अग्रे व्याख्यात्रा प्रत्युदाहरणं प्रस्तूयमानं वर्तते। तत् श्रुत्वा इतोपि स्पष्टता कदाचित् स्यात् इति चिन्तयामि। कथयति गुणवचनेनेति किं गोभिर्वपावान् गोभिः गवां माध्यमेन वपावान् एषः वर्तते। कथयति गो सम्बन्धी क्षीरादिभोजनेन देवदत्तस्य वपावत्वम् इत्यस्ति तत्कृतत्वं, किन्तु न गुणवचनोऽसौ। नाम वपाशब्दः गुणवचनः नास्ति। अतः प्रकृते समास गोभिर्वपावान् इत्यत्र गोवपावान् इति समासो न भवति इति भावः। सम्यक् इति तृतीया समासप्रपञ्चे प्रथममिदं सूत्रम् अस्माभिः पठितं। तृतीया तत्कृतार्थेन गुणवचनेन इति। सम्यक्। इदानीम् अग्रिमं सूत्रं वयं पश्यामः। अग्रे च सूत्रं भवति पूर्वसदृशसमोनार्थकलहनिपुणमिश्रश्लक्षणैः इति। सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। तत्र पूर्वसदृशसमोनार्थकलहनिपुणमिश्रश्लक्षणैः इति एकमेव पदम्, एकपदात्मकमिदं सूत्रं वर्तते। तृतीयाविभक्तेः एकवचनान्तमिदं पदं भवति। विग्रहस्तु द्रष्टव्यः। तत्र व्याख्याता कथयति एतैरिति, नाम तृतीयान्तम् एतैः प्राग्वदित्युक्तं खलु। तत्र पृथक् पृथक् सर्वान् शब्दान् कथयन् अस्ति व्याख्याता। पूर्वसदृशसम ऊनार्थकलहनिपुणमिश्रश्लक्षण एतैरित्यर्थः। कथयति नाम अत्र विग्रहः ज्ञेयः इत्थं। पूर्वश्च सदृशश्च समश्च ऊनार्थश्च कलहश्च। पुनः ऊनार्थ इत्यत्रापि विग्रहः अस्ति। ऊनम् अर्थः यस्य सः ऊनार्थः। सम्यक्। कस्यचित् शब्दविशेषस्य इति भावः। कलहश्च निपुणश्च मिश्रश्च श्लक्षणश्च। पूर्वसदृशसमोनार्थकलहनिपुणमिश्रश्लक्षणाः इतरेतरयोर्द्वन्द्वः। तेषां पूर्वसदृशसमोनार्थकलहनिपुणमिश्रश्लक्षणानां क्षन्तव्यः श्लक्षणाः पूर्वसदृशसमोनार्थकलहनिपुणमिश्रश्लक्षणाः तैः पूर्वसदृशसमोनार्थकलहनिपुणमिश्रश्लक्षणैः इति इतरेतरयोगद्वन्द्वसमासः अत्र अस्ति इति बुद्धौ स्थापनीयम्। समीचीनं। ततः
अग्रे मासपूर्व इति आदौ सूत्रार्थः अवगतः खलु। अत्र नाम तदेव सुवामन्त्रितपराङ्गवत्स्वर इत्यतः सुप् सः सुपा समासः प्राक्डारसमासः इत्यतः समासः तत्पुरुषः विभाषा तृतीया तत्कृतार्थेन गुणवचनेन इत्यतः तृतीया इति च अनुवर्तते इति भावः। अस्तु, तर्हि सूत्रार्थः दृष्टः खलु। तृतीयान्तम् एतैः प्राग्वत् नाम तृतीया तत्पुरुषसमासः भवति, तत्पुरुषसमासः भवति इति भावः। तत्पुरुषेऽपि तृतीया तत्पुरुषसमासो भवति इति भावः। सम्यक्। अग्रे कथयति मासपूर्व इति मासेन पूर्व इति विग्रहः इति कथयति। सम्यक्। मासेन पूर्वः मासात् प्राग् उत्पन्न इत्यर्थः। एवं खलु। माष्टा पूर्वसु लौकिकविग्रह एतेन समासः पूर्वसदृशसमोनार्थ इत्यादिना प्राग्संज्ञा सुबलुप् इत्यादिकं कृत्वा मासपूर्वः इति भवति। व्याख्याता कथयति यद्यपि अवधित्वसम्बन्धे अन्यारादिदर्थे दिक्शब्दान् ज्योतिर्पदाजाः युक्ते इति दिक्शब्दयोगे पञ्चमी प्राप्ता दिशि दृष्टः शब्दः दिक्शब्द इत्यभ्युपगमात् तथाप्यत एव ज्ञापकात् तृतीया। मासशब्दः मासेन पूर्वः तत्र पूर्वसदृशसमोनार्थ पूर्वशब्दयोगे प्रकृते तृतीया विभक्तिः अत एव ज्ञापकात् नाम तृतीयान्तस्य पूर्वशब्देन समासविधानसामर्थ्यात् अथवा ज्ञापकात् अत्र तृतीया विभक्तिः वक्तव्या। हेतौ तृतीया इत्यन्ये अन्ये केचित् एषा हेतौ तृतीया वर्तते केचन कथयन्ति। सम्यक्। मातृसदृशः सदृशशब्दः अस्ति खलु अग्रिमः, तस्य उदाहरणं ददाति। मातृसदृशः इति कथयति मात्रासदृशः इति विग्रहः। एवं खलु। पूर्वसदृशसमशब्दः अस्ति खलु अग्रिमः, पितृसम इति पित्रासमः इति विग्रहः कथयति। तुल्यैरतलोपमाभ्यां तृतीयान्यतरस्याम् इति तृतीया। सम्यक्। तुल्यार्थैः इति षष्ठ्यां षष्ठीसमासेनैव सिद्धमित्याहुः। तुल्यार्थैः ततलोपमाभ्याम् इति तृतीया इत्युच्यते खलु। तुल्यार्थैरन्यतरस्याम् इति पूर्वं किञ्चन सूत्रं पठितं वा? नैव, इदमेव सूत्रमेतेन उच्यमानं वर्तते। तुल्यार्थे ततलोपमाभ्यां तृतीयान्यतरस्याम्, तेन षष्ठी अपि भवति खलु, पूर्वं पठितं खलु अस्माभिः। अतः कथयति तुल्यार्थे इति षष्ठ्यां षष्ठीसमासेनैव सिद्धमित्याहुः केचन। इदं तृतीयासमासः कुतः अपेक्षितः इति कथयन्ति केचन। अग्रे ऊणार्थ इति। ऊणार्थे कथयति उदाहरणसूचनमिदं माशोनम् इति। माशोनं कार्षापणं कथयति माशाख्यपरिमाणविशेषेण ऊनं परिमाणम् इत्यर्थः। अतएव ज्ञापकात् अवधित्वे तृतीया हेतौ वा एतत् सूत्रविधानसामर्थ्यादेव अत्र तृतीयान्तस्य ऊणार्थकेन समासः विहितः वर्तते इति कृत्वा एतत् ज्ञापकेनैव अवधित्वे अपि तृतीया विभक्तिः भवति, अथवा हेतौ वा तृतीया एषा वक्तुं शक्या इति कथयति। अर्थग्रहणं च ऊनेन एव सम्बध्यते, न तु पूर्वादिभिरपि समसदृशोः पृथगुपादानात्। अन्यथा सम इत्येव वा गृह्णीयात् अथवा सदृश इत्येव वा गृह्णीयात्, परन्तु पृथक् पृथक् ग्रहणं कृतम् इत्यनेन ज्ञायते अर्थशब्दः ऊनशब्देन सहैव सम्बध्यते इति भावः। तर्हि ऊनशब्दः स्वयं तु अत्र प्रवृत्तिमर्हत्येव, परन्तु ऊणार्थे यः अन्यः कश्चन शब्दः सोऽपि अत्र प्रवृत्तिमर्हति इति भावः। तदेव च कथयति अर्थग्रहणस्य प्रयोजनमाह इति। किं प्रयोजनमाह? माशविकलमिति इति प्रयोजनमाह। सम्यक्। माशेण विकलम् इति विग्रहः। विकलमपि ऊणार्थे प्रयुज्यते। कोऽर्थः? हीनमित्यर्थः। पूर्वतृतीया नाम हेतौ तृतीया वा अथवा प्रकारान्तरेण वा तृतीया वक्तुं शक्या इति भावः। अग्रे कथयति वाक्कलः इति। वाचाकलः इति विग्रहः। सम्यक्।
तत्र कलः शब्दः सूत्रे एव अस्ति खलु, अतः वाचाकलः वाक्कलः। अग्रे निपुणशब्दः अस्ति, आचारनिपुण, आचारेण निपुणः इति विग्रहः कथयति। आचारहेतुकनैपुण्यवान् इत्यर्थः, हेतौ तृतीया इति भावः। वाचाकलः इत्यत्र तु करणतृतीया इति चिन्तयामि। गुडमिश्रः, मिश्रशब्दः खलु अग्रे, गुडेन मिश्रः इति विग्रहः, अतः गुडमिश्रः इत्युच्यते। आचारश्लक्षणः, तत्र श्लक्षण इत्यस्य कोऽर्थः उत्तमः, समीचीनः। कथयति आचारेण श्लक्षणः इति विग्रहः, कुशलत्वं, कुशलः, श्लक्षणः नाम कुशलः, कुशलत्ववान् इत्यर्थः। अतः हेतौ तृतीया अत्रापि, क्व आचारेण श्लक्षणः। एवं खलु। इदानीम् अग्रे कश्चन विचारः उच्यते। कथयति ननु गुडसम्मिश्राः इत्यत्र कथं समासः? नाम गुडमिश्रः इति तु अस्तु, मिश्रशब्दस्तावत् साक्षादेव सूत्रे पठितः, समीचीनम्। अतः गुडमिश्रः इति भवति, परन्तु सम्मिश्रशब्दस्तु सूत्रे न पठितः खलु। सूत्रे तु मिश्रशब्दः एव पठितः। ततश्च समासे तदन्तविधिः न भवति, अस्माभिः पूर्वं पठितमस्ति। समासप्रत्ययविधौ तदन्तविधिप्रतिषेधः। किञ्च गते पाठे पुनरपि श्रुतम् आसीत्। किं? कृष्णंश्रितः इति तु युज्यते समासः, कृष्णश्रितः, परन्तु कृष्णं परमश्रितः इति तदन्तेन श्रितान्तेन समासो न भवति इति भावः। परन्तु गुडसम्मिश्राः इति श्रूयते खलु प्रयोगः, अतः गुडमिश्रः इति युज्यते, गुडसम्मिश्रः इति अथवा गुडसम्मिश्राः इति वा कथं युज्यते, कथं वा समासः अत्र इति उच्यते। कथयति सुबन्तविशेषणत्वे अपि समासप्रत्ययविधौ तदन्तविधिप्रतिषेधः इत्युक्तमेव खलु। तत्राह तस्य प्रयोगस्य साधनाय, गुडसम्मिश्राः दहनः इति साधनाय काचिद्युक्तिः, कश्चन सिद्धान्तः प्रतिपाद्यमानः वर्तते। किमाह मिश्रग्रहणे सोपसर्गस्यापि ग्रहणमिति मूले पश्यन्तु। मिश्रग्रहणे सोपसर्गस्यापि ग्रहणं, नाम सूत्रे मिश्रशब्दः यः स्वीकृतः वर्तते, तत्र कश्चन धातु, तत्र कश्चन उपसर्गः यदि प्रयुक्तः वर्तते, तर्हि सोपसर्गस्यापि तत्र ग्रहणं कर्तव्यं समासाय इति। कुतः? तदेव पृच्छति व्याख्याता अपि। कुत इच्छित आह, नाम कुतः एवमुच्यते, कथमेवमुच्यते इत्यत आह, नाम अत एव कथयति। किं कथयति? मिश्रञ्चेति सूत्रम् अस्ति। किं? मिश्रं चानुपसर्गमसन्धौ इत्यस्य सूत्रम्। अस्य सूत्रस्य अर्थः यदि सामान्यतया चर्च्येत अथवा अवलोक्येत तर्हि नूनमेव तत्र अत्रत्यस्य विचारस्य अवगमने स्पष्टता भविष्यति। तत्र मिश्र इत्येतदुत्तरपदम् अनुपसर्गं तृतीयान्तात् परम् अन्तोदात्तं भवति, असन्धौ गम्यमाने इत्युच्यते। गुडमिश्राः, त्रिमिश्राः, सर्वमिश्राः इत्यादिकं तत्र उदाह्रियते। गुडसम्मिश्राः इति तत्र चर्च्यते। कथयति तस्य अर्थम् अत्र व्याख्याता अपि कथयन् अस्ति, अतः अर्थं पश्यामः। कथयति असन्धौ मिश्र इत्युत्तरपदं मिश्रं चानुपसर्गमसन्धौ इत्येतस्य अर्थं कथयन् अस्ति। किं? कः अर्थः? असन्धौ, न सन्धिः, असन्धिः, तस्मिन् असन्धौ मिश्र इत्युत्तरपदम् उपसर्गहीनं, नाम उत्तरपदं कीदृशं भवेत्? मिश्र भवेत्। अपि च कीदृशं भवेत्? उपसर्गहीनं भवेत्। तत्र उपसर्गः यः कोऽपि प्रयुक्तः न स्यात्। तृतीयान्तात् परम् अन्तोदात्तम् इति तदर्थः। कस्य अर्थः? मिश्रं चानुपसर्गमसन्धौ इत्येतस्य। कथयति अत्र अनुपसर्गग्रहणात् इतरत्र मिश्रग्रहणे सोपसर्गत्वं विज्ञायते इत्यर्थः। अन्यथा अत्र अनुपसर्गकथनस्य अपेक्षैव न स्यात् खलु, वा न वा? अतः अत्र
अनुपसर्गग्रहणात् इत्थं ज्ञायते यत् मिश्रशब्दस्य सोपसर्गस्यापि ग्रहणं समासाय समोनार्थकलः निपुणमिश्रलक्षणैः इत्यत्र भवति इति भावः। अतः गुणेन सम्मिश्राः गुणसम्मिश्राः दहानाः इति प्रयोगः नूनमेव शक्यः इति उच्यते। समीचीनम्। ततः अग्रे वार्तिकम् एकम् अस्ति, अवरस्योपसङ्ख्यानम् इत्यस्ति। नाम एते पूर्वादयः ये शब्दाः परिगणिताः खलु, तत्र तेषु अवरशब्दस्यापि उपसङ्ख्यानं कर्तव्यम्। पूर्वसदृशसमोनार्थकलः निपुणमिश्रलक्षणावरैः इत्येतावत् सूत्रं कर्तव्यमिति भावः। परन्तु अवरशब्दः सूत्रेण न दृष्टः, प्रयोगस्तु क्वचित् दृष्टः, वार्तिककृता, अतः वार्तिकम् उक्तम् अवरस्योपसङ्ख्यानम्। उदाह्रियते मूले मासेन अवरः मासावरः। अवरः नाम लघुः, कनीयान् वा न्यूनः वा कथयति। मासेन पूर्वः इत्यर्थः, पूर्वः इत्यपि भवितुमर्हति। न्यून इत्यर्थे ऊनार्थकत्वादेव सिद्धं। नाम न्यूनार्थे यदि अवरशब्दः प्रयुज्यते तर्हि ऊनार्थकत्वादेव सिद्धिर्जायते। परन्तु पूर्वशब्दार्थे यदि अवरशब्दः प्रयुक्तः तर्हि तु वार्तिकमिदं पठनीयमेव। अतः येन मासेन अवरः मासावरः इति उदाहरणं यथा सिद्ध्येत् तदर्थं। समीचीनम् इति एतावान् विशेषः पूर्वसदृशसमोनार्थकलः निपुणमिश्रलक्षणैः इत्यादि सूत्रे भवति। अधुना तत्र अग्रिमं सूत्रं पठ्यते। तत्र सूत्रं च तद् इत्थम् अस्ति। व्याख्याता इङ्गितं करोति, कर्तृकरणे मूले द्रष्टव्यं। कर्तृकरणे कृता बहुलम् इत्युच्यते। सम्यक्। कर्तृकरणे इति प्रथमान्तं पदं भवति, प्रथमाविभक्तेः द्विवचनान्तं भवति। कर्ता च करणं च कर्तृकरणे। सम्यक्। एवं कर्तृकरणे तत्र नैव सप्तम्यन्तमस्ति, क्षन्तव्यः। कर्ता च करणं चेति नास्ति। कर्ता आरम्भे तु एवमेव विग्रहः कर्तव्यः। कर्ता च करणं च कर्ताकरणं कर्तृकरणं समाहारद्वन्द्वः, तदेव व्याख्याता कथयन् अस्ति। कर्ता च करणं चेति समाहारद्वन्द्वात् सप्तमी। समीचीनं। तृतीया इत्यनुवर्तते वा न वा? कुतः तृतीया तत्कृतार्थेन गुणवचनेन? किञ्च अन्याः अपि अनुवृत्तयः काः? समासः, सुपः, सः सुपा, सुपु, तत्पुरुषः इत्यादिकं सर्वं व्याख्याता कथयति। प्रत्ययग्रहणपरिभाषया तदन्तग्रहणं नाम तृतीयान्तं। तृतीया अपि का? टा भ्यां भिस् इति प्रत्ययत्रयस्य नाम खलु तृतीया। अतः प्रत्ययरूपा एव तृतीया। अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति परिभाषया तृतीयान्तमित्यर्थः लभ्यते। कथयति कृता इत्यपि तथैव। नाम कृतपि कश्चन प्रत्ययः अस्ति, कृता इति तृतीयान्तम् अस्ति सूत्रे। अतः कृता अर्थात् कृदन्तेन, यतोहि केवलस्य प्रत्ययस्य तु प्रयोगो न भवति। बहुलम् इति प्रथमान्तम् अस्ति। बहुलम् इत्यस्य कोऽर्थः इति च वयं जानीमः। क्वचित् प्रवृत्तिः, क्वचिदप्रवृत्तिः, क्वचित् विभाषा, क्वचिदन्यदेव इत्यादिकं सर्वं पूर्वं श्रुतमसकृत् कथयति। तदाह कर्तृकरणे चेति। सम्यक्। सूत्रार्थः द्रष्टव्यः मूले। कर्तरि करणे च तृतीया, कृदन्तेन बहुलं प्रागवत्। नाम कर्तरर्थे करणार्थे च विहिता वर्तते या तृतीया, तदन्तं सुबन्तं कृदन्तेन, नाम कृदन्तेन सुबन्तेन सह समस्यते, बहुलं समस्यते। प्रागवत् नाम तत्पुरुषसमासो भवति। तदेव कथयति व्याख्याता। प्रागवत् इति समस्यते सः तत्पुरुषेत्यर्थः। सम्यक्। व्याख्याता कथयति इह कृतग्रहणेन क्तप्रत्यये एव गृह्यते।
कृतग्रहणेन क्तप्रत्ययः एव अत्र गृह्यते, बहुलग्रहणात् इति भाष्यं, नाम भाष्ये तद् उक्तं वर्तते। सम्यक्। अपि च करणतृतीया, कर्तरितृतीया विस्तरेण अस्माभिः विभक्त्यर्थप्रकरणे पठिता वर्तते। कथयति अग्रे, अतः क्तान्तमेव उदाहरति, नाम क्तान्तमेव उदाहरति, न तु अन्यविधं कृदन्तमिति भावः। सम्यक्। कथयति, हरिणात्रात इति पालितीत्यर्थः। हरिणात्रातः अर्थात् पालितः, त्रयं पालनिति धातोः क्तान्तं भवति त्रातः इति। हरिणात्रातः, हरित्रातः मूले उक्तं खलु, हरिणात्रातः हरित्र, तृतीयान्तं कर्तरितृतीया वर्तते, क्व हरिणा इत्यत्र। त्रातः इति क्तान्तं प्रथमान्तमिदं। समीचीनं। ततः नखैर्भिन्नः नखभिन्नः, एवम् अस्मिन् विषये व्याख्याता न कथयन्नस्ति, परन्तु वयम् उदाहरणं द्रष्टुं शक्नुमः। नखैर्भिन्नः नखभिन्नः, नखैः इति करणे तृतीया, नाम भिन्नक्रियायां भेदनक्रियायां नखाः करणरूपाः, अतः करणे तृतीया अस्ति सा इति। समीचीनम्। अतः नखैः भिन्नः नखभिन्नः इति किल उच्यते। अतः प्रकृते प्रकृतसूत्रेण समासः नखभिन्नः इति रूपं सिद्धं भवति। सम्यक्। इति एकमेकम् उदाहरणं प्रदत्तम्। प्रत्युदाहरणमपि द्रष्टव्यं, परन्तु तत्पश्चादस्ति। ततः पूर्वं काचित् परिभाषा अत्र द्रष्टव्या वर्तते। व्याख्याता कथयति, ननु कृदन्तस्य समर्थविशेषणत्वे अपि समासप्रत्ययविधौ तदन्तविधिप्रतिषेधात् नखनिर्भिन्नः इत्यत्र न स्यात्। नाम कृदन्तस्य समर्थविशेषणं, नाम कृदन्तं यद्भवति तद् समर्थेन स्वमस्यते इति खलु उच्यते। तर्हि कृदन्तस्य समर्थत्वं भवत्येव खलु। कथयति, समासप्रत्ययविधौ तदन्तविधिप्रतिषेधात्, परन्तु समासविधौ तदन्तविधिर्न भवति इति प्रतिषेधात् नखनिर्भिन्नः इति न स्यात्। नाम नखनिर्भिन्नः, क्तान्तं तु भिन्न इति शब्दस्वरूपं, न तु निर्भिन्न इति शब्दस्वरूपं, वा न वा? क्तान्तेन उच्यते, न तु क्तान्तान्तेन उच्यते। क्तान्तशब्दः भिन्न इति, निर्भिन्न इति तु क्तान्तान्तशब्दः। क्तान्तान्तेन समासः न उच्यते, क्तान्तेनैव उच्यते। क्तान्तान्तेन कुतः न इति चेत् तदन्तविधेः निषेधः उच्यते। तथैव यथा कृष्णं परमश्रितः इत्यत्र समासः न भवति, तथा यथैव च अधुनैव चिन्तितम् अस्माभिः गुणैः सम्मिश्राः इत्यत्र, परन्तु तत्र युक्तिः दर्शिता। तथैव प्रकृते नखैः निर्भिन्नः इत्यत्र समासः न स्यात्। कुतः? यतोहि भिन्न इति शब्दः क्तान्तः, न तु निर्भिन्न इति शब्दः। निर्भिन्न इति शब्दस्तु क्तान्तान्तः वर्तते, परन्तु समासः तु अपेक्षितः। अतः तत्र परिभाषा उच्यते। परिभाषा का अस्ति? आम्, कृतग्रहण इति व्याख्याता कथयति। कृतग्रहण इति मूले द्रष्टव्यम्। कृतग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इत्युच्यते। व्याख्याता कथयति, परिभाषेयं गतिरनन्तरः इति सूत्रे भाष्ये स्थिता। सम्यक्। गतिरनन्तरः इत्यत्र भाष्ये एषा परिभाषा उक्ता वर्तते इति भावः। तर्हि कृतग्रहणे गतिकारकपूर्वस्यापि ग्रहणं कोऽर्थः? अस्याः परिभाषायाः अर्थः अधुना सम्यक् ज्ञेयः। सम्यक्। अर्थात् कृतग्रहणे तत्र कृतग्रहणं यत्र कृतं वर्तते तत्र गतिपूर्वकस्य कारकपूर्वस्यापि कृदन्तस्य ग्रहणं कर्तव्यम्। यथा कर्तृकरणे कृता बहुलमिति, तत् कृतः ग्रहणं कृतं वर्तते खलु। अतः अत्र कृतस्य नाम कृतः नाम कृतप्रत्ययस्य अथवा कृदन्तस्य गतिपूर्वकस्यापि ग्रहणं कर्तव्यं, कारकपूर्वस्यापि ग्रहणं कर्तव्यं। सम्यक्। गतिपूर्वकस्य तु उदाहरणमिदमेव अस्ति। किं?
नखनिर्भिन्नः निर इत्येतस्य गतिसंज्ञा अपि भवति खलु भिन्न इति कृतान्तम् अतः गतिपूर्वकत्वं कृतान्तं निर्भिन्न इत्यस्यापि ग्रहणं भविष्यति समासार्थम् अतः नखैः निर्भिन्नः नखनिर्भिन्नः इत्यपि समासः भवति सम्यक् एवमेव तत्र कारकपूर्वस्यापि उदाहरणं भवति तद् क्षेपे इत्यत्र अस्माभिः पठिष्यते अवतप्ते नकुलस्थितम् अवतप्ते नकुलस्थितं तत् कारकपूर्वस्यापि ग्रहणस्य उदाहरणं तत्र अस्माभिः अवलोकयिष्यते तत् अनुपदमेव आगमिष्यति सम्यक् इति अस्याः परिभाषायाः प्रयोजनम् इदानीं प्रत्युदाहरणानि सन्ति तानि पश्यामः कथयति कर्तृकरणे इति किं नाम कर्तृर्थे तृतीया अपेक्षिता करणार्थे च तृतीया अपेक्षिता तादृशं तृतीयान्तं कृतान्तेन समस्यते अथवा कृता समस्यते कृदन्तेन समस्यते यदि कर्तरि तृतीया नास्ति करणे तृतीया नास्ति तर्हि तु न तर्हि तत्र प्रत्युदाहरति किं भिक्षाभिरुषितः उषितः नाम अत्र स्थितः वर्तते कथयति हेतौ तृतीया नाम भिक्षाभिः उषितः नाम अस्य अत्र वासः वर्तते तत्र कारणं किं भिक्षाः कारणं सन्ति भिक्षाः इति न स्वीकर्तव्याः वर्तन्ते अतः एषा हेतुतृतीया वर्तते भिक्षाभिः एषा कारणतृतीया नास्ति कर्तृतृतीया नास्ति अतः अत्र भिक्षोषितः इति समासोऽपि न भवति इति भावः भिक्षाभिः उषितः इति असमस्तं वाक्यमेव प्रयुक्तमिति भावः कथयति बहुलग्रहणं सर्वोपाधिव्यभिचारार्थम् एवं खलु नाम सर्वविधस्यापि उपाधेः व्यभिचारार्थं बहुलग्रहणं वर्तते कोऽर्थः उपाधिः नाम तत्र उपाधिः नाम लक्ष्यभूताः ते के कृतः नाम कृदन्तप्रत्ययाः व्यभिचारार्थं तवतु तवत्वादिविषये प्रवृत्तिः मा भूत् एवं खलु इति बहुलग्रहणसामर्थ्यम् एतदेव उक्तं खलु नाम बहुलग्रहणसामर्थ्यात् कृतप्रत्ययः एव कृद्रूपः अत्र गृह्यते अन्यविधः यः सर्वोऽपि कृदन्तः वर्तते तस्य ग्रहणं मा भूत् तस्य व्यभिचारार्थं नाम तस्य निवृत्त्यर्थं तस्य प्रवृत्तिः न भवेत् तदर्थं बहुलग्रहणं कृतं वर्तते तस्य फलं किं प्रयोजनं किं तद् कथयति तेन नाम बहुलग्रहेण दात्रेण लूनवान् इत्यादौ न दात्रेण करणे तृतीया वर्तते लूनवान् इति तवत्तु प्रत्ययान्तं कृदन्तं च वर्तते तथापि एतेन सह समासः न भवति अन्यथा दात्रलूनवान् इति अनिष्टः समासः भवति स्म अनिष्टं रूपं भवति स्म अतः बहुलग्रहणसामर्थ्यात् कृतप्रत्ययस्यैव ग्रहणं भवति तदितरेषां तवत्वादिनां कृतप्रत्ययानां प्रकृतिग्रहणं न भवति इति अस्याः पङ्क्तेः आशयः वर्तते सम्यक् कृता किं काष्ठैः पचतितराम् इत्युच्यते व्याख्याता कथयति अतिशयेन पचति इत्यर्थः अतिशायने तिङश्च नाम अतिशायने तमविष्ठनौ तिङश्च इत्यनुवृत्तौ द्विवचनविभज्योपपदे तरबीयसुनौ इति तरपु नाम पचति तरपप्रत्ययः भवति तद्धितेषु पठिष्यते अग्रे तद्धितप्रत्ययः एषः ततः कथयति किमे तिङाव्ययघादां वद्द्रव्यप्रकर्षे इत्यां नाम तत्र आं प्रत्ययः भवति पचति तर आम् अत्र तद्धितान्तेन समासनिवृत्त्यर्थं कृतग्रहणमिति भावः एवं खलु नाम कृता इति ग्रहणं तद्धितान्तेन अथवा तद्भिन्नत्वेनापि प्रत्ययान्तेन समासः यथा न स्यात् अत एव काष्ठैः पचतितराम् इत्यत्र काष्ठैः करणतृतीया अस्ति चेदपि प्रकृते काष्ठपचतितराम् इति समासो न भवति अन्यथा अत्रापि अनिष्टः समासः भवति स्म इति भावः इति एतावान् विशेषः एतत् सूत्रगतः वर्तते
अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयीन् नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्पुरुषसमासप्रकरणस्यास्य अयं द्वितीयः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।